षष्टितमः सर्गः। सम्पाति पुरावृत्तवर्णनम्। ततोः कृतोदकं स्नातं तं गृध्रं मरीयुथपाः उपविष्टा गिरौ दुर्गे परिवार्य समन्ततः तमङ्गदमुपासीनं तैः सर्वैर्हरिभिर्वृतं जनितप्रत्ययो हर्षात् सम्पातिः पुनरब्रवीत् कृत्वा निःशब्दमेकाग्र शृण्वन्तो हरयो मम तथ्यं सङ्कीर्तयिष्यामि यथा जानामि मैथिलीम् अस्य विन्ध्यस्य शिखरे पतितोऽस्मि पुराह्यहं सूर्यातपरीताङ्गो निर्दग्धः सूर्यरश्मिभिः लब्धसंज्ञस्थो षड्रात्राद्विवशो विह्वलन्निव वीक्षमाणो दिशः सर्वा नाभिजानामि कञ्चन ततस्तु सागरान् शैलान् नदीः सर्वा सरांसि च वनानि च प्रदेशांश्च समीक्ष्य मतिरागमत हृष्टपक्षगणाकीर्णः कन्दरान्तरकूटवान् दक्षिणस्योदधेस्तीरे विन्ध्योऽयमिति निश्चितः आसीच्छात्राश्रमः पुण्यः सुरैरपि सुपूजितः ऋक्षिर्नाशकरो नाम यस्मिन्नुग्रतपाभवत् 8 वर्षसहस्राणि तेनास्मिन् ऋषिणा विना वसतो मम धर्मज्ञा स्वर्गते तु निशाकरे अवतीर्य च विन्ध्याग्रात् कृच्छ्रेण विषमाच्छनैः तीक्ष्णदर्भां वसुमतीं दुःखेन पुनरागतः तं ऋषिं द्रष्टुकामोऽस्मि दुःखेनाभ्यागतो भृशं जटायुषो मया चैव बहुशोऽधिगतो हि सः तस्याश्रमपदाभ्यासे वपुवाताः सुगन्धिनः वृक्षो नापुष्पितः कश्चित् अफलो वा न विद्यते उपेत्य चाश्रमं पुण्यं वृक्षमूलमुपाश्रितः द्रष्टुकामः प्रतीक्षेऽहं भगवन्तन्निशाकरम् अथ पश्य मधुरस्थं ऋषिं ज्वलिततेजसं कृताभिषेकं दुर्दर्शमुपावृत्तमुदन्मुखं तं वृक्षाः सृमराव्याघ्रा सिंहा नागाः सरीसृपाः परिवार्योपगच्छन्ति धातारं प्राणिनो यथा ततः प्राप्तं ऋषिं ज्ञात्वा तानि सत्त्वानि वै ययुः प्रविष्टे राजन् यथा सर्वं सामात्यकं बलं ऋषिस्तु दृष्ट्वा मां प्रीतः प्रविष्टाश्राश्रमं पुनः मुहूर्तमात्रा निष्क्रम्य ततः कार्यमपृच्छत सौम्य वैकल्यतां दृष्ट्वा रोम्णान्ते नावगम्यते अग्निदग्धा विमोपक्षौ त्वैव प्रणीता तव गृध्रद्वौष्णदृष्टपूर्वं मे मातरिश्वसमौजवे गृध्राणां चैव राजानौ भ्रातरौ कामरूपिणौ ज्येष्ठो हि त्वन्तो सम्पाते जटायुरनुजस्तव मानुषं रूपमास्थाय गृह्णीताञ्चरणो मम किन्ते व्याधिसमुत्थानं पक्षयोः पतनं कथं दण्डो व्यायं कृतः केन सर्वमाख्याहि पृच्छतः इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये 24सहस्रिकायां संहितायां किष्किन्धाकाण्डे सम्पाति पुरवृत्तनुवर्णनं नाम षष्टितमः सर्गः। जानकीकान्तस्मरणं। जय जय राम राम।